अथ 14 सर्गः। पुत्रशोकार्दितम् पापाविसंज्ञम् पतितम् भुवि विचेष्टमानमुत्प्रेक्ष्य ऐक्ष्वाकमिदमब्रवीत् पापम् कृत्वेव किमिदम् मम संश्रुत्य संश्रवम् शेषे क्षितितले सन्नस्थित्याम् स्थातुम् त्वमर्हसि आहुः सत्यम् हि परमम् धर्मम् धर्मविदो जनाः सत्यमाश्रित्य च मया त्वम् धर्मम् प्रतिचोदितः संश्रुत्य शैब्यश्येनाय स्वाम् तनुम् जगतीपतिः प्रदाय पक्षिणे राजा जगामगतिमुत्तमा तथा ह्यलर्कस्तेजस्वी ब्राह्मणे वेदपारगे याचमाने स्वके नेत्रे उद्धृत्या विमना ददौ सरिताम् तु पतिः स्वल्पाम् मर्यादाम् सत्यमन्वितः सत्यानुरोधात् समये वेलाम् स्वाम् नातिवर्तते सत्यमेकपदम् ब्रह्म सत्ये धर्मः प्रतिष्ठितः सत्यमेवाक्षया वेदाः सत्येनावाप्यते परम् सत्यम् समनुवर्तस्व यदि धर्मे धृता मतिः सवरः सफलो मेस्तु वरदो ह्यसि सत्तमा धर्मस्यैवाभिकामार्थम् मम चैवाभिचोदनात् प्रव्राजयसुतम् रामम् त्रिः खलु त्वाम् ब्रवीम्यहम् समयम् च ममार्येमम् यदि त्वम् न करिष्यसि अग्रतस्ते परित्यक्ता परित्यक्ष्यामि जीवितम् एवम् प्रचोदितो राजा कैकेय्या निर्विशङ्कया नाशकत्पाशमुन्मोक्तुम् बलिरिन्द्रकृतम् यथा उद्भ्रान्तहृदयश्चापि विवर्णवदनोऽभवत् सधुर्यो वै परिस्पन्दन् युगचक्रान्तरम् यथा विकलाभ्याम् च नेत्राभ्यामपश्यन्निव भूमिपः कृच्छ्राद्धैर्येण संस्तभ्य कैकेयीमिदमब्रवीत् यस्ते मन्त्रकृतः पाणिरग्नौ पापे मया धृतः सन्त्यजामि स्वयम् चैव तव पुत्रम् सह त्वया प्रयाता रजनीदेवि सूर्यस्योदयनम् प्रति अभिषेकाय हि जनस्त्वरयिष्यति माम् ध्रुवम् रामाभिषेकसम्भारैस्तदर्थमुपकल्पितैः रामः कारयितव्यो मे मृतस्य सलिलक्रिया सपुत्रया त्वया नैव कर्तव्या सलिलक्रिया व्याहन्तास्य शुभाचारे यदि रामाभिषेचनम् न शक्तोऽद्यास्म्यहम् द्रष्टुम् दृष्ट्वा पूर्वम् तथा मुखम् हतहर्षम् तथानन्दम् पुनर्जनमवाङ्मुखम् ताम् तथा ब्रुवतस्तस्य भूमिपस्य महात्मनः प्रभाता शर्वरी पुण्या चन्द्रनक्षत्रमालिनी ततः पापसमाचारा कैकेयी पार्थिवम् पुनः उवाच परुषम् वाक्यम् वाक्यज्ञारोषमूर्च्छिता किमिदम् भाषसे राजन् वाक्यम् गररुजोपमम् आनाययितुमक्लिष्टम् पुत्रम् राममिहार्हसि स्थाप्य राज्ये मम सुतम् कृत्वा रामम् वनेचरम् निःसपत्नाम् च माम् कृत्वा कृतकृत्यो भविष्यसि सतुन्न इव तीक्ष्णेन प्रतोदेन हयोत्तमः राजा प्रचोदितो भीक्ष्णम् कैकेय्या वाक्यमब्रवीत् धर्मबन्धेन बद्धोऽस्मि नष्टा च मम चेतना ज्येष्ठम् पुत्रम् प्रियम् रामम् द्रष्टुमिच्छामि धार्मिकम् ततः प्रभाताम् रजनीमुदिते च दिवाकरे पुण्ये नक्षत्रयोगे च मुहूर्ते च समागते वसिष्ठो गुणसम्पन्नः शिष्यैः परिवृतस्तथा उपगृह्याशु सम्भारान् प्रविवेश पुरोत्तमम् सिक्तसम्मार्जितपथाम् पताकोत्तमभूषिता सम्भ्रष्टमनुजोपेताम् समृद्धविपणापणा महोत्सवसमायुक्ताम् राघवार्थे समुत्सुकाम् चन्दना गुरुधूपैश्च सर्वतः परिधूमिता ताम् पुरीम् समतिक्रम्य पुरन्दरपुरोपमाम् ददर्शाम् दः पुरम् श्रीमान् नानाध्वजगणायुतम् पौरजानपदाकीर्णम् ब्राह्मणैरुपशोभितम् यष्टिमद्भिः सुसम्पूर्णम् सदश्वैः परमार्चितैः तदन्तः पुरमासाद्य व्यतिचक्रामतम् जनम् वसिष्ठः परमप्रीतः परमर्षिभिरावृतः सत्त्वपश्यद्विनिष्क्रान्तम् सुमन्त्रम् नाम सारथिम् द्वारे मनुजसिंहस्य सचिवम् प्रियदर्शनम्
तमुवाच महातेजाः सूतपुत्रम् विशारदम् वसिष्ठः क्षिप्रमाचक्ष्व नृपतेर्मामिहागतम् इमे गङ्गोदकघटाः सागरेभ्यश्च काञ्चनाः औदुम्बरम् भद्रपीठमभिषेकार्थमाहृतम् सर्वबीजानि गन्धाश्च रत्नानि विविधानि च क्षौद्रम् दधिघृतम् लाजा दर्भाः सुमनसः पयः अष्टौ च कन्या रुचिरा मत्तश्च वरवारणः चतुरश्वो रथः श्रीमान्निस्त्रिंशो धनुरुत्तमम् वाहनम् नरसंयुक्तम् छत्रम् च शशिसन्निभम् श्वेते च वालव्यजने भृङ्गारम् च हिरण्मयम् हेमदानपि नद्धश्च ककुद्मान् पाण्डुरो वृषः केसरी च चतुर्दंष्ट्रो हरिश्रेष्ठो महाबलः सिंहासनम् व्याघ्रतनुः समिधश्च हुताशनः सर्वे वादित्रसङ्घाश्च वेश्याश्चालङ्कृता स्त्रियः आचार्या ब्राह्मणा गावः पुण्याश्च मृगपक्षिणः पौरजानपदश्रेष्ठा नैगमाश्च गणैः सह एते चान्ये च बहवः प्रीयमाणाः प्रियम्वदाः अभिषेकाय रामस्य सह तिष्ठन्ति पार्थिवैः त्वरयस्व महाराजम् यथा समुदिते हनी पुष्ये नक्षत्रयोगे च रामो राज्यमवाप्नुयात् इति तस्य वचः श्रुत्वा सूतपुत्रो महाबलः स्तुवन् नृपतिशार्दूलम् प्रविवेश निवेशनम् तम् तु पूर्वोदितम् वृद्धम् द्वारस्था राजसम्मताः न शेकुरभिसंरोद्धुम् राज्ञः प्रियचिकीर्षवः ससमीपस्थितो राज्ञस्तामवस्थामजज्ञिवान् वाग्भिः परमतुष्टाभिरभिष्टोतुम् प्रचक्रमे ततः सूतो यथा पूर्वम् पार्थिवस्य निवेशने सुमन्त्रः प्राञ्जलिर्भूत्वा तुष्टावजगतीपतिम् यथा नन्दति तेजस्वी सागरो भास्करोदये प्रीतः प्रीतेन मनसा तथा नन्दयनस्ततः इन्द्रमस्याम् तु वेलायामभितुष्टावमातलिः सोजयद्दानवान् सर्वांस्तथा त्वाम् बोधयाम्यहम् वेदाः सहाङ्गा विद्याश्च यथा ह्यात्मभुवम् प्रभुम् ब्रह्माणम् बोधयन्त्यद्य तथा त्वाम् बोधयाम्यहम् आदित्यः सह चन्द्रेण यथा भूतधराम् शुभा बोधयत्यद्य पृथिवीम् तथा त्वाम् बोधयाम्यहम् उत्तिष्ठसु महाराज कृतकौतुकमङ्गलः विराजमानो वपुषा मेरोरिव दिवाकरः सोमसूर्यौ च काकुत्स्थ शिव वैश्रवणावपि वरुणश्चाग्निरिन्द्रश्च विजयम् प्रदिशन्तु ते गता भगवती रात्रिः कृतम् कृत्यमिदम् तव बुद्ध्यस्व नृपशार्दूल कुरु कार्यमनन्तरम् उदतिष्ठत रामस्य समग्रमभिषेचनम् पौरजानपदाश्चापि नैगमश्च कृताञ्जलिः स्वयम् वसिष्ठो भगवान् ब्राह्मणैः सह तिष्ठति क्षिप्रमाज्ञाप्यताम् राजन् राघवस्याभिषेचनम् यथा ह्यपालाः पशवो यथा सेना ह्यनायका यथा चन्द्रम् विना रात्रिर्यथा गावो विना वृषम् एवम् हि भविता राष्ट्रम् यत्र राजा न दृश्यते एवम् तस्य वचः श्रुत्वा सान्त्वपूर्वमिवार्थवत् अभ्यकीर्यत शोकेन भूय एव महीपतिः ततस्तु राजा तम् सूतम् सन्नहर्षः सुतम् प्रति शोकरक्ते क्षणः श्रीमानुद्वीक्ष्योवाच धार्मिकः वाक्यैस्तु खलु मर्माणि मम भूयो निकृन्तसि सुमन्त्रः करुणम् श्रुत्वा दृष्ट्वा दीनम् च पार्थिवम् प्रगृहीताञ्जलिः किञ्चित् तस्माद्देशादपाक्रमत् यदा वक्तुम् स्वयम् दैन्यान्न शशाकमहीपतिः तदा सुमन्त्रम् मन्त्रज्ञा कैकेयी प्रत्युवाचः सुमन्त्रराजा रजनीम् रामहर्षसमुत्सुकः प्रजागरपरिश्रान्तो निद्रावशमुपागतः तद्गच्छत्वरितम् सूतराजपुत्रम् यशस्विनम् राममानय भद्रम् तेनात्र कार्या विचारणा अश्रुत्वा राजवचनम् कथम् गच्छामि भामिनी तच्छ्रुत्वा मन्त्रिणो वाक्यम् राजा मन्त्रिणमब्रवीत् सुमन्त्ररामम् द्रक्ष्यामि शीघ्रमानय सुन्दरम्
समन्यमानः कल्याणम् हृदयेन ननन्द च निर्जगाम च सप्रीत्या त्वरितो राजशासनात् सुमन्त्रश्चिन्तयामास त्वरितम् चोदितस्तया व्यक्तम् रामाभिषेकार्थे इहायास्यति धर्मराट् इति सूतो मतिम् कृत्वा हर्षेण महता पुनः निर्जगाम महातेजा राघवस्य दिदृक्षया सागरः ह्रदसङ्काशात् सुमन्त्रोऽन्तः पुराच्छुभात् निष्क्रम्य जनसम्बाधम् ददर्शद्वारमग्रतः ततः पुरस्तात् सहसा विनिःसृतो महीपतेर्द्वारगतान् विलोकयन् ददर्श पौरान् विविधान् महाघनानुपस्थितान् द्वारमुपेत्यविष्ठितान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 14 सर्गः।